ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. निर्वाणसौधः मृत्युञ्जयस्वामिनः आरोग्यशान्तिपूर्णानि करिष्यमाणस्य भ्रातृः कङ्कणं धारयेत् ध्रुवन्ते राजावरणं ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयन्तं देहे वाचनमजनयन्त देवास्तं विश्वरूपाः पशवो वदन्ति अनिग्रहजलशं ब्रह्मवाये विलासमैदेवनाथं सुमङ्गलस्य सदनभवानासिः आत्माः राजविद्याश्वादयन्ति शस्त्राणं बलवं पुत्रवत्तं तमेवानादिर्भवः सङ्कीर्णाः राष्ट्रविद्वानां सुमङ्गल्यं विद्वन्ति द्वायुः यजमानस्य पितृसुराभिकण्टकदोषपीडाकरः खण्डसकल आरोग्यसौख्यवस्तुतङ्गः यजमानस्य पुत्रः धर्मासुप्रिः रूपेणः मृत्युञ्जयस्वामिता विशेष आरोग्यशान्ति मृत्युञ्जयस्वामिता जपपूर्णासन विशेषपूजानि यजमानस्य कङ्कणं धारयेत् ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಕೃಷ್ಣಾಂತರಂ ವಿಷ್ಣುಂ ಸುಂದರಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ ವಕ್ರತುಂಡಮಹಾಕಾಯಕೋಟಿಸೂರ್ಯಸಮಪ್ರಭ ನಿರ್ವಿಘ್ನಂ ಕುರು ಮೇ ದೇವ ಸರ್ವಕಾಲೇಷು ಸರ್ವದಾ ಗಣಾನಾಂ ತ್ವಾ ಗಣಪತಿಂ ಭವಾಮಹೇ ಕವಿಂ ಕವೀನಾमुपस्थवस्तुतं ಏಕರಾಜಂ ವಂದನಾಂ ಬ್ರಹ್ಮಣಸ್ಪದ ಆನಸ್ಕಂಧನ್ನೋ ದೇವಿ ಶ್ರೀರಸಾನಂ ಮಹಾಗಣಾಧಿಪತಯೇ ನಮಃ. ನಮೋ ದೇವಿ
सृष्टाकारादिकासव्या सर्वावस्थागतः सृष्टिकर्त्री ब्रह्मरूपादोत्ते गोविन्दरूपिणी संहारद्रूपादिरोधानश्वरी तदा शुभानुग्रहः पञ्चसत्यपरायणः भानुमण्डलमध्यस्थाधैर्यमाने तद्वासना भगवती तत्त्वमानसहोदरी वन्दे शरणशोत्पन्नविपन्नमूलावलिः सतस्तुतिशोधना सहस्राक्षी शाश्वतात् आत्मन्नतिवितरणे वर्णस्वविधानि जगदारोपनिकमापं ज्ञातं ज्ञातप्रदासुश्रीमन्तसिन्धुः तत्त्ववादविकसकलागमसन्दोह शुद्धिसम्पूर्णमुक्तिकपुरुषार्थपुरापूर्णाबोधिनी भुवनेश्वरी अम्बिकानामिन्दनाथि ब्रह्मेन्द्रसेवितः नारायणानुरूपानामरूपानुसः ह्रीङ्कारेणेवतिरुध्याये योपादेवजित राजा राजाधिराजीरन्ध्राजीववचन अञ्जलीरमणीरस्तारकिङ्कर्णेकः नवाराकिन्दुधन प्रतिरूपातिगृहारक्षात्रिराशलग्नि रामारमणं पठ कामकामकलारूपकजम्बुसुप्रिया कल्याणी जगदीकण्डकरुणारससागरः कलावतीकलालापाकान्ताकादम्बरीगृह परलाभावनेनापारुणैकविश्वामिकवेदवेद्यामिन्दासनिकासने विधात्रिवेदनिष्ठमायानिकासने क्षेत्रस्वरूपक्षेत्रे क्षेत्रक्षेत्रभवामि क्षेत्रमुक्ता क्षेत्रवानासमसिद्ध विजयायुनानन्द्यानन्दादिनवत्सरमात्माभिमाकेशे अन्यमण्डलवासे भक्तिमकल्पविदः पशुपात्रिमोदिसंस्कृताशेषुपाशनसुदाचारवर्तिकः आपद्यागसन्तप्तान्वादाचण्डिलकरुणीतापसराध्या अनुमध्यातमोपहासिरिसर्वदरक्षातः चिदेकरस्वरूपिणी स्वात्मानन्दावली भूतानन्दसन्देहपराप्रत्यक्षरूपा पश्यन्ति कलविदता मध्यमादैकरूपा भक्तवान् संसुख कामेश्वरः प्राणानि विदग्धाकानबुद्धितः शृङ्गारसम्पूर्णाचार्यदर्शितः कोट्यानपि कन्यादिन्दुमण्डलवासिनी तथो यादाक्रमानन्तः तत्प्रपत्तिः सद्यप्रासादि विश्वसाक्षी साक्षिवृत्त षडङ्गदैकाकाशाढ्युण्डपरिपूरित नित्यज्ञानोपमादिवानसुतानि नित्यषोडशकारोपास्विकण्ठान्तशरीरिणी परामृतरामोपासितारमेश्वरी महाकामेश्वरः पुरुषाद्वारको मुनिः भक्तः तमो वेदभानुमत्वा सन्ततिः शिवदूती शिवाराध्या शिवमूर्ति शिवकरी शिवप्रिया शिवपराशिष्टे सचित्तपुरुषः अप्रमेया सुप्रकाशानोवासानोदर नित्यश्रीजगन्रोपादलसत्यजलात्मिकः आयुर्वेदात्रिः सन्ध्यान्तर्बन्धनसेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थितः निःश्रीमयीमानत्ययौवनानन्दशान्ति तदपूर्णतरक्ताक्षीवरपाटलगण्डभोः चन्दनागवतीर्थानुशान्ते कुसंप्रया कुशला कोमलागाध गुरुकुण्ठा कुलेश्वरी कुलकुण्ठाद्या पौलमार्च तत्परसेवितः कुमारगणनाथां भातुस्तिः पुस्तिः मतिकृतिः कान्ते स्वस्तिमते कान्ते नन्दिनी विघ्ननाशिनी तेजोवते त्रिण्यानुवाचे कामरूपिणे माननी हंसिनी मातः मलयासनमासनि सुनिकेतने सिन्धोषोभनासुरनायक आनकण्ठे कान्तिमते शोभिनी सुब्रह्मण्य मंत्रेश्वरी वामदेवी अजोवस्ताविवृतः सिद्धेश्वरी सिद्धविद्याः सिद्धमाते शस्वनिः
विलासिताः राजलक्ष्मी कोशराः सुब्रह्मण्येश्वरी साम्राज्यसंघासागरनेकः दीक्षिता चैत्यशवनी सर्वलोकशङ्करी सर्वाग्रवती सावित्री सच्चिदानन्दरूपिणी एषकाला परिचिह्ना सर्वगा सर्वमय सरस्वती शास्त्रमही मुखापादरूपिणी सर्वोपाधि विनिवृत्ता सदा शुद्धिकृताः सम्प्रदायेश्वरी साध्वी गुरुमण्डलोपिणी कुलोत्पीठामहाराज्यामायामधीमहि गणालवृक्षकाराध्यमोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेषि दक्षिणामूर्तिरुद्रसनकालसमाराध्येश्वरधानप्रदाने चित्तरानन्दकलिकापरे मधुपूर्णैकधि नाम कालकीर्तानन्दविग्रहश्वरे नित्याग्रप्रतिष्ठानामुक्तिदानप्रतिष्ठि नास्यकल्याणैकरोद्धानं भागीयतः भवतावसुताविष्णुपादनसम्बद्धायुकुलकामरजनाधारमुद्रः आज्ञातिसंहिताभक्तचित्तकेकिगणानः लोकवर्गोद्वयमुक्तिदानकारकः महेश्वरी महाकाली महादासमहासनः अपर्णाचन्द्रिकाचन्द्रः मुद्रासंयोजने क्षराचरपितासर्वलोकेषु विश्वदारिणे विभज्जदातिसुभगानं गदाचूर्णाचलः स्वर्गापगताशुद्धजपा विश्वरतान्तिः गोजो गतिदुर्गः यज्ञलोकाभिरब्दाराध्यात्मादर्शमाणवेदसप्रियः महतीवेदगन्धारसप्रियः ईराराध्यात्मादोपादगा विश्वलोकभोपराकाश प्राणप्रप्राणरूपिणी मातामदैवतानन्दमन्त्रीरसुराजगोपविपरीतेस्नेह निस्त्रगुण्यापरापरः सत्यकानन्दलोपासामरसप्रायणपत्रिकामाणाकामरुकामरुपिणिः कदादेविकालकलसंघासेविः पुष्टापरातनापूजापुष्करापुष्करेषणः परञ्ज्योतिपरन्दामपरमाशहस्तापाशहन्ते मोक्तामुक्तः नित्यत्तामुदासंस्कासत्करुतासत्करूपा सर्वान्तर्यामिषिः नमामि ब्रह्मजननी बहुरूपमुक्तः सवित्रेक्षनाथः शाकरात्रिः प्राणेश्वरी प्राणदात्री पञ्चाक्षरपुष्करादिव्यक्तस्तावीरमालयप्रभोः मुकुन्दमुक्तनियामोलविग्रहरोपणि भावधामोरोहन्ये वचक्ररोहसन्तस्सानाशास्त्रसारामन्त्रसाराप्रबोधने पुराणवीरुद्धामा वैभवानमदजन्ममध्यजरासप्तहरनिष्कान्तानि सर्वोपनिषदुत्कृष्टाशान्तादीकाकलप्रगः कल्पनालयिताकाष्ठाकान्ताकाण्डाविरुद्धः कालकालमुक्ताकालवेदविरुद्धः कनकदानकलीलाविग्रहराणि विजयाक्षरमुक्तायन्तक्षत्रप्रसादिने अन्तर्मुखसमाराधनविधुमुखसंगतः दहीपूर्णविस्तापप्रमाणे विवरणमायमानं भासां प्रधानसुरपतिः संसारपङ्कजगन्नासमुद्रपण्डितः युद्धक्रियायुद्धगन्धमानसौखिने धर्माधाराधनारक्षाधनधायुगर्भिणे विप्रप्रिया विप्रलोका विश्वभ्रमणकारिणे विश्वाद्वासैर्भवावैश्वरे विश्वभद्रयोन्योन्या पुरस्कारोपिणे वीरकौस्तुभया वीरारेश्वरभामागोपिणे विद्वान्योनागरग्रन्थामैन्दवासना तत्त्वादिका तत्त्वमैन्दत्तमत्तसौखिनि सामगानप्रिया समसदायुगुरुवन्दिने सव्यावसरमग्रस्ता सर्वाप्रतिभं स्वस्ता स्वभावतः धीरा धीरा समसितः चैतन्याद्या समाराध्या चैतन्यसौप्रियः सदोदिता सदा कृष्णाकरुणानित्यपाठः दक्षिणाक्षरस्नेहकामिकः भूमिवेदाध्या वैभवदानि स्वप्रियास्मृतिः विघ्नं सवैभवामनस्वरूपामतिः महेशमङ्गलामतिः विश्वमाताजगन्धातिशालाक्षराण्यजगन्वाहनमोहानामहानमोहानमतिः गोपकेषु विमानस्थापकमणिवामहेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेरक्रिया पञ्चमे पञ्चभूतसुपञ्चसंयोगकारिणे राष्ट्रदेशां सर्वदाशं भुवने धनादरसुरानन्दगर्भणिकर्मवर्धिने लोकातीता गुणातीता सर्वातीता शास्त्रः अन्दुकसोरक्या बाधा लीलादिगौरवे मङ्गले सुखकरे सुरेशविस्वादिन सुवासिन्नासंवेदा शोभनाशङ्करमासः बिन्दुतर्पणसन्तुष्टा भवधातुपरामिता दशमत्वसमाराध्यापरासुरसङ्घरे नामबुद्धाकानगन्धाकानघ्नेश्वरी गोधिबुद्धादिकण्डेशीरूपणान्मतिपूरः अनगात्पूजाग्रः वाञ्छितार्थप्रदायः सापेशेनाथा शरद्वासिरूपिणे अवध्यान्यनामञ्जविधानुवाङ्गरूपिणः आवाहलोकिता सर्वाङ्गशासनासी चक्रादिजः श्रीमत्कृतसुन्दरी श्रीशिवः शिवसत्येतरुमितामिता एवं श्रीकृत्यादेव्याः आम्नां साहस्रकण्डभो भगवानस्यार्कोशीग्रः गौतः उत्तमः आरोग्यः गुणमुक्तः परतोत्तकण्डहारोग्यकण्टकदोषपीडापरिहारकण्ठ भगवान् सर्वाधिकण्डकस्त्रीशत्रुपीडापरिहारकण्ठ अतः शत्रुः उच्चारणार्थे ततः भगवान् सकलवामासर्वपुष्पशपीडापरिहारकण्ठ भगवान् पुत्रदेशु श्रीः गौतः सकल आरोग्य
ऋषिः परिगीतानीतानि रक्षामूलयर्षिर्नाम्ना सहस्रस्य वेदव्यासमहामये छन्दोमिश्रविदादेवो भगवान् श्रीकृष्णः ईशावासयन्त्रस्सः शान्तव्यं जते विष्णुं विष्णुं महाविष्णुं परविष्णुं महेश्वरमने गरुडवैकुण्ठम् अमामि पुरुषोत्तमं अस्य श्रीविष्णुरुद्रशास्त्रनामसूत्रमहामन्त्रस्यावेदव्यासपरमांशुरे मनुष्यत्वतः महाविष्णुपरमात्मश्रीरन्नारायणो अमृतां शुद्धोवान् श्रीरं देवकीरन्दनः तस्य विशक्तिः उत्तमः श्रवणो देवाय परमो मन्त्रः यन्तपन्नन्तमीचक्रीयकेरकं शान्तकं भागनादरहितस्सं तथाङ्गपाणचक्षोभ्यहरिनेत्रं विसामासामरसामेकरजन्मानन्दं परब्रह्मेति योनिः ततो सुदर्शनकालकृद्बन्धः श्रीविश्वरूपः इति ज्ञानम् यजमानस्य पितुः जन्मलग्नकुण्डदेवतः सर्ववैद्यकीयः तस्य चिकित्साकाले यजमानस्य मतः विशेषः शिरोरोगदोषस्थाने यजमानस्य मतः सकलपार्श्ववायुप्रमाणस्थाने मतः देह आरोग्यस्थाने सर्वाष्टकण्ठकदोषपीठापरिहारकण्ठ यजमानस्य पितुः सकलैकवर्षकाले तथा ज्योतिर्लिङ्गनामयसंस्थः नवाक्षत्रासिंहराशिः यजमानस्य जन्मस्थकेतुः सप्तमराहुग्रहदेवतासमेतः राहुमहावशः शुक्र अन्तर्दशावृत्तिकाले यजमानस्य भवतः सकलकुजदोष अन्वारकदोष नागदेवतादोष सत्त्वदोष यजमानस्य पूर्णकालसर्पयोगदोषपीडापरिहारकण्ठ यजमानस्य जन्मलग्नकुण्डलीः अनारोग्यकण्टकस्थाने अन्नहारसेवनस्थाने यजमानस्य कुटुम्बतः बन्धुवर्गतः मित्रसमेतः सर्वाष्टमतः सकल अन्नहारसेवनसंशत्वासनः भवतः देह श्रीरव्याधिस्तः दोषपीडापरिहारकण्ठ यजमानस्य पुत्रोः यजमानस्य सकलवैद्यालयस्थाने लिङ्गचिकित्साकाले यजमानस्य उत्तमस्पन्दनसमेतः भवतः शीघ्रव्यवः सकल आरोग्यः गुणमुखः परवर्तकण्डः साम्बपरमेश्वरस्य मृत्युञ्जयस्वामिगताचण्डे एकवारजगदाराः सहस्रनामः विद्याभिषेके विनियोगः अतः ध्यानं क्षीरोगन्धप्रदेशे सुब्रह्मण्यविलसत्सैकथैर्वर्तिताः आराकृतासमस्तस्फटिकमणिनिरे मोक्षे मण्डिताङ्गः शुद्धैरभ्रैर्गर्भैः उपरितञ्चदैवोत्तरैकूषवर्षैः आनन्देन पुनीयाः हरिनन्दगतशङ्कपाणिर्वन्दः भूपालोयस्तनाभिर्वेद सुरङ्गचन्द्रसूर्योतरेत्रे करुणाभाषाशिरो लोककल्पितहमायस्तवास्वयोम्भिः अन्तस्तम्यस्य विश्वं सुरोदकविभो भोगिनन्दर्वदैत्यैः चित्रं ब्रह्मं निरेत्रं त्रिभुवनमोक्षं विष्णुवीशं नमामिः ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशैलं पद्मनाभं सुरेशं विश्वाधारं जगदसुरेशं देववरदं शुभाङ्गं लक्ष्मीकान्तं परमनगरं योगरध्यानगम्यं वन्दे विष्णुं भवभयहं सर्वलोकैकनाथं मेघश्यामं वीतकोशे वासं श्रीवत्साङ्गं कौस्तुभं पुण्योपेतं पुण्डरीकाक्षं विष्णुं वन्दे सर्वलोकैकनाथं दशङ्खचक्रं सकलीलकुण्डलं सपीतवस्त्रं सरसीभूषणं सहापक्षसर्वलोकस्नेहं नमामि विष्णुं श्रीशान्तदुर्गं राजाजन्मादिनाथस्य हेरसिंहासनोपरिः आसीनमङ्गलश्यामहारायतक्षवनकृतं चन्द्राणां सुकृताहो श्रीवत्साङ्कितलक्ष्मणगणेशत्वकालाभ्यां विश्वं विष्णुभषत्कारो भूतोऽव्यवप्रभुः भूतगद्भूतमुद्भावो भूतात्माभूतवामनः भूतात्मा समुक्तानाहं परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रध्वक्षरेव च लोको लोकविदां वेदानदानपुरुषेश्वरः नारसिंहमुः श्रीमान् केशवपुरुषोत्तमः सर्वशर्वशिवस्थानं भूताभिः सम्भवो भावमवर्तः प्रभुवः प्रभुरेश्वरः निजं घोषं घोरादित्यापुष्कराक्षुभः अनादिनिधनो धातुविदाता धातुरुत्तमः प्रमेयो ऋषिकेशः अद्वनाभो वरप्रभो विश्वकर्मानस्तः सविष्टस्तमितो
बोधः क्रोधः कृत्कर्ता विश्वभावो महीधरः अच्युतः कृतः प्राणो प्राणो वासवानः अपां विग्रहस्तादामप्रमत्ता विशितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भारो वादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्येश्वरः अनुकूलस्तावर्तः पद्मीकर्णनिरीक्षणः पद्मनाभो विन्दाक्षरत्नगत्रशीलवृषभः जगद्जगद्धामः अहं शोकर्णध्वजः अतुलशरभोरीमासमयज्ञो विदर्हे सर्वलक्षणलक्षण्यो लक्ष्मीहासविचिञ्जयः विक्षरो मावो हेतुर्दामो वत्सः अगीधरो महाभावुरे कलाविताशनः उद्भवः शोभनो देवा श्रीहर्भः परमेश्वरः करुणं कारणं कर्ताः विकर्ता गहनो वपः विवसाजो व्यवस्थानः संस्थानः संदोषः अलब्धे प्रदास्तष्टस्तुष्टस्तुष्टसुदेशनः रामो विरामो जलो माधवो नेयो रजो रजः ईरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदग्धमः ऐवण्टपुरुषप्राणप्राणः प्रभुः हिरण्यगद्वशत्रुघ्नो व्याप्तो वायुभोषितः यतो दर्शनकामः परमेश्वरि परिग्रहः विग्रहः संवत्सरो दक्षोत्साहो विश्वदक्षिणः विस्तारस्तावरस्तानो भवान् वीर्योद्वयं मत्तो भक्तो महापुरुषो महाभोगो महातनः पिण्डस्वरिष्ठो भूतमयोपमहाभ्यः नक्षत्रणेमि नक्षत्रे च महक्षामः समेहनः यज्ञयुजो मयज्ञस्तः कृतं सत्तासदाविधिः सर्वदर्शैर्भूताकाशभवद्वधानमुद्गमं सुहृतः स्मुखः सूक्ष्मसुकोशसुभगस्सृज मनोहरो जितक्रोधो वीरवाहुद्विदारणः स्वापनः सुरशो व्यापी नैकात्मनैककर्मकृतः वत्सलो वत्सलो वत्सेरत्नगद्भोधनेश्वरः धर्मकृद्धर्मकृद्धर्मे सदा सत्सङ्गक्षरम् अभिज्ञाता सहस्रांशो निधानकटलक्षणकलस्थिने विसत्वसासिंहो भूतमेश्वरः आदिदेवो महादेवो देवेशो देवद्गुरुः उत्तरो लोकसर्वोक्ता
कीर्तनः उत्तारणोपश्रुतिः पुण्योस्पत्तनाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽन्तस्ते यदनन्तरं प्रजापः तत्र सौरवीरात्मः विदिशोऽभ्यादिशोदशः अनादिर्बोधो लक्ष्मी सुवीरचराङ्गतः जननो जनजन्मादिः भीमो भीमपराक्रमः आदामयोदातः पुष्पः सर्वदामरः रूपकः सर्वदाकारः प्राणभक्ताः तत्त्वं तत्त्वविजयकात्मजन्मभक्तजरादिः अभूर्वः सस्वरस्थानः सविता प्रवितामहः यज्ञो यज्ञपतिरज्ञाय यज्ञाङ्गो यज्ञवाहनः यज्ञवद्यज्ञवद्यज्ञ यज्ञवो यज्ञसाधनयज्ञातवद्यज्ञानोक्षमन्नमन्नादेवचः आत्मजोनि स्वयंशातो वैकानस्थानरायणः एतदीनन्दनः सप्तश्रीशप्रावणः शङ्करुनन्दकी शक्तिः शाङ्गसन्धानदानरङ्गमाणक्षोभ्य सर्वब्रह्मणायः सर्वब्रह्मणायवन्नतिः अनवामीनते शाङ्गे शङ्गे छत्रे चरन्दकसेवान्नारायणविष्णुः वासुदेवो रचितुः अनवामेकते शाङ्गे शङ्गे छत्रे चरन्दके दिवानारायणविष्णुः वासुदेवो रचितुः अनवामेकते शाङ्गे शङ्गे छत्रे चरन्दके दिवानारायणविष्णुः वासुदेवो रचितुः वासुदेवो रचितुमन्नतिः यथीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं विद्यानामशेषेण प्रकीर्तितं यैदं शृणुधारितं यस्तारुपरिकीर्तये नाशुभं रामया किञ्चित् सौभद्रे यजमानवः नमस्ते ಒಂದು ಮೂರು ಸಾವಿರ ಏನು ಈಗ ಎಷ್ಟು ಗಂಟೆಗೆ ಹೋಗಿರೋದು ಅಲ್ಲಿ ಹೋಗಿ ಕನ್ಫರ್ಮೇಷನ್ ಮಾಡ್ಕೊಂಡು ಆಯಿತಾ ಏನು ಇರಲಿ ಏನು ತೊಂದರೆ ಇಲ್ಲ ಎಲ್ಲ ಮುಗಿದ್ಮೇಲೆ ನಿಮ್ಮದು ಪೂರ ಪಾದಪುಷ್ಪ ಸಮರ್ಪಣೆ ಮಾಡಿ ಇದು ಮಾಡ್ಕೊಂಡು ಓಕೆ ಆಯ್ತು इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रविध्यानमशेषेण प्रकीर्तितं यैदं शृणुधारितं यस्तात्परकीर्तये शुभं प्राप्य किञ्चित् सौभद्रे यजमानवः वेदान्तब्राह्मणस्य च क्षत्रियो विद्यवैशोधनसंवृत्तस्य शुद्धसुगमवाप्य ब्रह्माप्ति प्राप्य धर्ममप्राप्ति चार्थमाप्य रामानमप्य प्रजाप्ति चाप्य प्रजभक्तिमाप्य सुदोत्ताय सुधिसर्गतवान् सः सर्ववासुदेवस्य नाम्ना विभक्तकीर्तयेत् शरत्तात्मकिपुरं ध्यातुरामदेवशः अचलां श्रियमाप्नोतिः श्रेयः प्राप्नुनाभयं तजितापद
वैष्णाभिः ओम अस्य श्रीरुद्रसर्वस्य अहोरिजनश्वचण्डः सङ्कर्षणमूर्तिस्वरूपयो सामादित्यः परमपुरुषस्य स्वरुद्धो देवता अग्निगतचरमाजानिष्टिकायागमसतरुद्रेजमाभिषेके विनियोगः सकलस्य रुद्राध्याय श्रीरुद्धो देवता एकाम्बाच्यचन्दः विश्ववस्तुतः विश्ववन्तयः सप्तामुष्टिगोपे जगत्यो परमे श्री साम्बसदाशिवो देवता भवानि चिन्तनति जते जते विनियोगः अग्निहोत्रामयनिष्ठानामः पूर्णमासकृतिदेव्यावः चातुर्मासान्तरत्यमाभ्यामः निरूढवशुकन्धाभ्यामिकाभ्यां
पुष्पादगेभ्यः नमः सकत्याः प्रवाहाय च नमः हिरण्याः प्रपत्याः नमः इदं शलाक्याः नमः नवग्ने सर्वस्ते च नमः ओष्ठादगेभ्यः नमः सर्वादगेभ्यः नमः काट्याः सर्वदेशाः नमः हृदयाः सर्वेषां नमः पादं सभ्यानि च रजसां नमः शुष्कां वेदाः नमोप्याः गौरोप्याः नमः ऊर्ध्वाः सोर्णाः नमः वर्णाः वर्णसिद्धाः नमः अग्रमाणाः विघ्नते नमः अत्युगते नमो मंत्रिकेभ्यो देवानां नमो विक्षणकेभ्यो नमो विचिन्तकेभ्यो नमो नरतेभ्यो नमाविवकेभ्यः नामे अन्नसस्पदे लग्नमे लोकेशां पुरुषामेषाः पशूनामाध्ये भावो येषां कञ्चनामो याते रुद्रः शुभातनो शुभाविश्वाहरेशदीः शुभालुप्तस्य वेशदयानो नवजीवसेः इमानं बुद्धान्तसे कमर्पणेक्षेभ्येरानुतमनानिमतें यथा नश्यमसद्धिपदे चतुष्पदे विश्वं पुष्टं धामे अस्मिन्मातरं प्रणामोद्भवोद्भवेक्षेभ्येराज नमसाभिदेवतित्यं तेजोस्तमराधे यथा दशमतोरुद्धपरिभो वानो महन्तरपदानो अन्तकन्नामक्षन्तकमानवक्षीलं मानो मदिवितरमोदमातरं निजानामस्तनमोरुत्तरीर्षः मानस्तोकेतलके माना आयुषीमानो गोषुवानो अश्वे सुदेशवीरान्नाः रुद्राभ्यन्तर्विश्वं तर्मसावयगनाः ते गुरुगमृषद्धे तेभ्येराध स्वं नमस्ते ते अस्तु रक्षा समादिशा देवाभ्यधा सदशर्मायच्चर्विवराः स्तुहे सुदन्ततुलं प्राणं पुरन्नवीवतुमहत्तमुद्रां अन्यन्ते स्तनपदसेनाः ऋणोपसेयोनतुमपेशस्तुमदकायोः अवस्थितानलबद्धसन्तमित्वशोकात्मिधापडया गिरिष्टराशिवतमाशमोस्मनाभवनमेवक्षः आजं यथाकृतशानादरागिरागिकरिलाविलोकनमस्ते अस्तु भगवः नास्ते शास्त्रगम्यतयो अन्ये स्वं योगदत्वाः सहस्रामे सहस्रमाहोस्तवेते दासामेषामोदवः राशिनमपाकविः सहस्राणि सहस्रशो रुद्रादिमोघं तेषां सहस्र युधर्वन्मानन्दस्मिन्हन्तरव्यन्तरिक्षेवादीनीलग्रीवाशिकण्ठाः सर्वारक्षमाचराणि लग्रीवाशिकण्ठानि गणम्बुद्धः उपस्थिताः ये रुचेस्तस्मिन्दराणि लग्रीवविग्रह ये भूतानामधिपत्यो विसिकाशकवर्तिनः ये अन्येषु विविधन्यपात्रेषु युवतधनां हे पदामकरक्षः ऐलभुगाविदः ये तीर्थानि प्रदन्दसतामन्त्वक्षिण्डिनः हे एतावन्तस्तभोजानं सच्चदशोद्धातस्वदेशां सहस्र विदधन्मानं सर्वोर्ध्वेभ्योऽव्यज्ञानन्तरक्षेभिः येषामन्तर्मान्तदर्शने समस्ते द्वादशाकाशदश दक्षिणादशापतिच्छेदशादीच्छेदश आस्ते नमस्ते नमोदयन्ते इन्द्रिष्मयोत्सवद्वेषैः सम्भोधपितानिः ॐ जन्मतन्मिदामे सुगन्धिं पुष्टिवर्धनं पूर्वाणमयवन्दनान् तत्त्वो भक्ष्येमावतारातयो रुद्राभ्याक्षेषो तौ रुद्राविश्वामोणावे तस्मै रुद्राय नमोऽस्तु नमस्ते विष्णुनाथाय विश्वस्य देवशक्तामहे तौ मनसार्थं नमो रुद्रेवसंवस्यः अयं मे स्तुवदानं मे वदवत्तरजम्भे विश्ववेशं शिवानिदर्शनगीते सा समैतं पाशामुक्तोमत्तानन्तरे तानित्यस्तमाय सर्वान् विचारमुक्तभे स्वाहा स्वाहा ॐ नमो भगवते विष्णुवे तानात्मन्तिरसोत्तमाविशन्तगते भातेनाभ्यागस्वः अस्वहनाशिवो अग्नाविष्णुः यदोषसेनावर्धन्तुमाङ्गिरहरुन्धे पादेविरागतम् पादस्तमे कुसवस्तमे दैवस्तमे कुसुस्तमे दीर्घस्तमे नवस्तमे शुभस्तमे भोगस्तमे नामस्तमे सुदिस्तमे ज्योतिस्तमे सुवस्तमे प्राणस्तमे मानस्तमे मानस्तमे सोस्तमे चित्तञ्चमादे पञ्चमास्तमे वरस्तमे चतुष्टमे सोपञ्चमे नक्षत्रमे वरञ्चमे औजस्तमे सास्तमे आदित्यमे चरान्तमे आत्मान्तमे तनुस्तमे सर्वतमे वर्मतमे अन्धान्तमे स्थान्तमे अरुणस्तमे शरीरान्तमे यत्तञ्चमजपञ्चवनन्तस्तमे वामस्तमे वस्तमे अन्नस्तमे जीवातमे महिमातमे वरिमातमे परिमातमे पुष्पान्तमे बुद्धन्तमे बुद्धिस्तमे सत्यन्तमे श्रद्धातमे जगत्तमे धनन्तमे वसस्तमे पुलिस्तमे वीराचमे मोदस्तमे जातञ्चमे विश्वान्तमे सूक्तञ्चमे सुरतञ्चमे वित्तञ्चमे वेद्यञ्चमे भूतञ्चमे भेषञ्चमे सुगन्धमे सुगतञ्चमे रुद्धञ्चमे रुद्धिस्तमे रक्तिञ्चमे कर्तिस्तमे वदिस्तमे स्मरिस्तमे चन्दमे वदिस्तमे प्रियञ्चमे अनुकामस्तमे कामस्तमे सर्ववर्णस्तमे रत्नञ्चमे जयवस्तमे वस्तस्तमे सप्तमे विभक्तमे गगनञ्चमे यन्तातमे भक्तातमे चैवन्तमे दुस्तमे विश्वञ्चमे महात्तमे संयुक्तमे घातञ्चमे भूतमे त्रिलोकमे दीर्घञ्चमे वैस्तमापञ्चमे निपञ्चमे यक्षञ्चमे नामयञ्चमे जीवातुस्तमे दीर्घातञ्चमे अमित्वञ्चमे धन्यञ्चमे शिवञ्चमे शीलञ्चमे दूषातमे सुधनञ्चमे ऊर्ध्वमे सर्वदातमे विजस्तमे विसस्तमे विपञ्चमे वरुतमे सद्धिस्तमे सपीतिस्तमे विशिष्टमे वृष्टिश्च येचञ्चमोद्धञ्चमे वैस्तमे रायस्तमे पुष्टञ्चमे पुष्टिस्तमे विभुचमे प्रभुचमे भौचमे भूयस्तमे पूर्णञ्चमे पूर्णतञ्चमे विधिस्तमे पूजामास्तमे अग्निञ्चमे किञ्चमे विहायस्तमे राहास्तमे मासाहास्तमे हिराहास्तमे मुद्राहास्तमे कल्पास्तमे गोधूमास्तमे दीर्घवस्तमे नमस्तमे शालाकास्तमे दीवास्तमे अश्वास्तमे प्रतिकास्तमे गरीयस्तमे बलवदास्तमे
शीघ्रः सकल आरोग्यः गुणवत्ता समेतः शीघ्रः सकल ग्रह आगमनः अष्टमशनि अनन्तकण्ठकरोषपीडापरिहारकण्ठ सांब परमेश्वर श्रीकृष्ण स्वामी नमः एकपादनाराः कृष्णाभिषेकस्नानं सम्पूर्णं श्री कृष्णार्पणमस्तु। अथवा विद्वानस्य आगमनकुण्डलीः अस्तेः वन्नो वीरप्रसादकसहभोजविष्टारामशते साज्ञानदासमागन्तजनाः निज सहस्रदेव सहसा सहस्रः वन्दुरिन्द्रो वन्दुदेवासदेवो वन्दुर्भोगावरणो जातवेदाः वन्दुं विशालीगते मानुषीयाः आदिरोः वन्दोतपासा सतोषाः अभिः वन्दोदवसस्तरैः यातपासा विशालिशालिशत्रो वन्द नित्यहारप्रहदस्युः विश्वाससंध्य आरात्मनः वन्दिमन्यो अभिभूत्वजासयं ब्रह्माणोः अभिमानुषाः विश्वकस्वने सहोदि सदाः मानवस्वास्मो जहत्रानासुरीः अमागसन्तमपरेतो वस्मितवत्पादविशस्तवचेतः अन्ताः बन्धो अततज्जगैरामं स्वातमद्भामतेजाजनेः अजन्ते स्वपद्वैहद्वाङ्गुदादिशीलस्साहुरे विश्वरायः अन्नोः वज्रन्नन्नपिबालावत्सहनावतस्सूतमोहध्यापे अभिप्रेहितसुनतो भावनेनामृत्काणि चिन्तनानुभूति युवामि चेतन्नन्मद्धो ग्रामवाहुवांशदातमत्पिबाधः यजाहनो सर्गमानसंतो विशामानासो अग्निदेवमन्योदशितः साहस्रसेनास्तस्मभुरे भूतवेगेधे तत्त्वा यशत्मविवाकस्वदेवरोधविवाहाः सहस्रवन्नविवाकवस्ते विजन्गणकामणङ्गे शत्रोवन्न उद्गत्तेः पादोन्मारूपत्रे वशीवशन्ते सेवत्वं देवोः बहूनामासनन्दवेदो विषं तगे संशेषादे तत्तरत्पयाः विशामयं सुमन्तर्दोषं विजयानन्दहेः विशेषगन्धानिवानप्रभोः अस्माकं बन्धो अधिकामाभिः पुरुषः शत्रुपीडापरिहारकण्ठ शत्रुपुच्छलनार्थे सकलवामासर्तविदुष्टोषपीडापरिहारर्थे यजमानस्वतः शत्रुसंहारदेवीः महादुर्गिदेवतापितृमानस्य पितृः शीघ्रमः ममतः उत्तमः आरोग्यसमेतः शीघ्रतः सकलगुणमतः प्राप्तकण्ठः दुर्गासुप्रकरणपरिशये जातवेदसे स्वनभावसोमवरादीयतर्गहातवेदः नरः परशामित्राविश्वानाविसन्धं वेदादग्निः आमद्विवर्णातरसाचलन्यं वैहोतनिकर्मवरेदतिष्ठाः वृद्धां देवी तं शरणमहं प्रपद्ये सुतरसर्वसे नमः अग्ने त्वं रामजानभ्यो अस्मान् वस्तः निर्गतुर्गाणविश्वाः पुस्तप्रत्ययोहानवर्देववातो गात्रयानिशक्योः विश्वान्यो नित्यमजातवेदान्मनाववेदान्तोषे अग्ने तुलं मनसाग्नानमस्मान् नभोद्यविदातुमूलः नूतनाजं सर्वानमग्नमन्निगं भुवेव परमतरस्ताहात् नरः परशामिघ्राणविश्वाक्षाममेधो अधिदुर्गादग्निः तत्त्वोषीकमेकद्वरेषो धनास्तभोतानन्विगतस्ते स्वां कामेतरकं प्रकृत्यस्माकं सञ्च